अथ श्रद्धासूक्तम्। ॐ श्रद्धयाग्निः समिध्यते श्रद्धया हूयते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियं श्रद्धे ददतः प्रियं श्रद्धे दिदासतः प्रियं भोजेषु यज्वस्वस्माकमुदितं कृधि यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं त्वयि नान्यथेनोऽस्ति न कर्म लिप्यते नरे। श्रद्धा देवा यजमाना वायुगोपा उपासते श्रद्धां हृदय अयाकूत्या श्रद्धया विन्दते वसु श्रद्धां प्रातर्हवामहे श्रद्धां मध्यं दिनं परि श्रद्धां सूर्यस्य निमृचि श्रद्धे श्रद्धापयेहनः। ॐ शान्तिः शान्तिः शान्तिः।